அனைவருக்கும் எஸ்பி ஸ்லோகாசின் இனிய வணக்கம் ஸ்ரீ வாராகி அம்மனின் கவச்ச ஸ்தோத்திரத்தை இந்த பதிவில் நாம் பார்க்கலாம் ஸ்ரீ குருப்யோ நமகம் अयवारावचस्यालोचन ऋषि अनुष्टुपंदीवाराहीदेवता ओं बीज ग्लौ शक्ति स्वाहेकीलक मम सर्वशत्रुनाशनाते जपे विग ध्यानम् द्याद्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादिमातृभैरवसेवितां ज्वलन्मणिगणप्रोक्तमकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतै समस्तैर्विविधं बिभ्रतिं मुसलं हलं पात्वा हिंस्रान् हि कवचं भुक्तिमुक्तिपलप्रदम् पटेत्रिसन्ध्यं रक्षार्तं घोरशत्रुनिवृत्तिदं वार्तालिमे शिरः पातु घोराही पालमुत्तमं नेत्रे वराह वदना पातु कर्णौ तताञ्जनी ग्रानं मे रुन्धिनी पातु मुखं मे पातु जम्भि पातु मे मोहिनी जिह्वां स्तम्भिनी कण्ठमादरात् स्कन्धौ मे पञ्चमी पातु भुजौ महिषवाहनां सिंहारूढाकरौ पातु कुचौ कृष्णमृगाञ्जिताम् नाभिं च शङ्गिनी पातु पृष्ठदेशेतु चक्रिणी खड्गं पातु च कट्यां मे मेढ्रं पातु च केदिनी गुदं मे क्रोधिनी पातु जगनं स्तम्भिनी तताम् चण्डोच्चण्डश्चोरुयुग्मं जानुनी शत्रुमर्दिनीं जङ्घाद्वयं भद्रकाली महाकाली च गुल्पयोः पादाद्यङ्गुलीपर्यन्तं पातु चोन्मत्तभैरवी सर्वाङ्गं मे सदा पातु कालशङ्कर्षणि तताम् युक्ता युक्तस्थितं नित्यं सर्वपापात् प्रमुच्यते सर्वे समर्थ्य संयुक्तं भक्तरक्षण तत्परं समस्तदेवता सर्वं सव्यं विष्णुः पुराधनीं सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्य सर्वविद्वेषसंहतिः वाराही कवचं नित्यं त्रिसन्ध्यं यप्पटेन्नरः तथाविधं भूतगणा न स्पृशन्ति कदाचन आपदशत्रुसोरादिग्रहदोषाश्च सम्भवाः माता पुत्रं यथावत्सं धेनुः पक्ष्मेव लोचनं तथाङ्गमेव वाराही रक्षा रक्षाति सर्वदा இதி ஸ்ரீருத்ரயாமல தந்திரி ஸ்ரீ வாராகி கவச்சம் சம்பூர்ணம் சக்தி வாய்ந்த இந்த வாராகி அம்மன் கவச்சத்தை நாம் துதித்து வழிபடும் போது வாராகி அம்மன் நம்மை அரண் போல பாதுகாப்பாள் போன்ற ஸ்லோகங்களுக்கும் ஆன்மீக விஷயங்களுக்கும் மறக்காமல் நம்ம சேனலை சப்ஸ்கிரைப் பண்ணுங்கள் நல்லதை நடக்கட்டும் நன்மையை பிறக்கட்டும் நன்றி வணக்கம்